इयं वैदिका मन्त्रदृशः पुराणा इन्द्रं यमं मातरिसानमाहु। वेदान्तिनो निर्वसनीयमेकं यं ब्रह्म शब्देन विनिर्दिशन्ति। शैवायमीशं शिवैतवोसन् यं वैष्णवा विष्णुरिति स्तुवन्ति। बुधस्तथार्हानिति बौद्धजैना सत्श्रीयकाले सत्शिख्य सन्तः। शास्त्रेति केचित् प्रकृति कुमारः स्वामीति मातेति पितेति भक्ता। यं प्रार्थयन्ते जगदीशितारं स एक एव प्रभुरद्वितीयः। स एक एव प्रभुरद्वितीयः। स एक एव प्रभुरद्वितीयः।